सद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। परम सम्माननीयाः व्यासश्री परिवारस्य महामान्याः सदस्याः, अस्माकं गुरुचरणाः काव्यशास्त्रे कृतभूरि परिश्रमः योगादिशास्त्रेऽपि तत्त्वनिष्ठाः विद्वांसः आचार्य प्रमोदचन्द्र मिश्रवर्याः, अस्माकं संयोजकाः महला महोदयाः दुर्गाचरण हरिदास विश्वनाथ महतो सुब्रत विश्वास कृष्ण प्रमुखाः अपि च अद्य आधारपुरुषत्वेन ये अस्माभिः सम्मिलिताः सन्ति लक्ष्मीकान्त सरंगिवर्यः युवान् विद्वांसः गंगाधर विश्वविद्यालयस्य न किमपि अधिकं वक्तव्यमस्ति। भवन्तः जानन्ति यत् इदानीम् अस्माकं व्यासश्री परिवारस्य ज्ञानगङ्गायात्रा प्रचलिता अस्ति। सम्पूर्णे विश्वे कश्चन संस्कृतस्य कम्पः इदानीम् अनुभूयते। यत् व्यासश्री परिवारस्य व्याख्यानमालायाः कम्पः सर्वत्र एकः एव नादः श्रूयते यत् इदानीं गवेषणा क्षेत्रे यत् करणीयं तत्तु व्यासश्री परिवारस्य तेन छात्राणां गवेषकाणां महान् उपकारः भवति। अस्तु, वयमपि तेषाम् एतादृश संसावाक्येन उत्साहिताः सन्तः अस्माकं कार्यम् अधिकं रुचिमन्तं करिष्यामः। तदर्थं सङ्कल्पमपि ग्रहीष्यामः। अद्य आलोचनं भविष्यति इदानीं भारतवर्षस्य लब्धप्रदेशसंस्कृत विद्वत्सु इमे जनाः अन्धाः सन्ति, तथापि संस्कृतस्य विभिन्नशास्त्रेषु तेषां महती गतिः वर्तते। एकस्य विश्वविद्यालयस्य ते छात्राः अपि सन्ति। संस्कृतकाव्यक्षेत्रे तेषां महत् योगदानम्। तेषां काव्यकृतिमुदरीकृत्य अस्माकं लक्ष्मीकान्तसरङ्गिवर्येण एव गवेषणं कृतं। विद्यावारिधि उपाधिः अपि लब्धा। तर्हि अद्य तेषां मुखात् एव वयं श्रुष्यामः कवि रामभद्राचार्य कृतिषु गवेषणाधारा संयोजकत्वेन शाब्दिकाः प्रशांत कुमार महला महोदयाः सन्ति। अस्माकं कल्पवृक्षतुल्य आचार्याः सत्पति महोदयाः अपि अचिरात् आगमिष्यन्ति। प्रमोदचन्द्र मिश्रवर्याः इदानीं समागताः सन्ति गुरवः। अतः वयं तावत् परमोल्लासेन कार्यक्रममिदम् अग्रे सारयामः। अनुरुन्धे अस्माकं ये वैदिकाः शरणरस महोदयाः इदानीं तु वैदिकनान्दीवाक्येन कार्यक्रममिदं प्रारम्भयिष्यन्ति। अहं सम्प्रार्थे दुर्गाशरणरस महोदयाः भवन्तः वैदिकनान्दीं स्थापयन्तु। तदनन्तरं प्रशान्त कार्यक्रमं झटित्येव चालयिष्यन्ति। दुर्गाशरणरस महोदयः। श्री वाजो वधुभक्षो अस्मान् रेतस्सिक्तममृतं बलाय विश्वे देवा अभियत्सं बभूस्तनवाधिनोतु परजयाधनेन वाज्यहं वाजीनस्यो उपहूतस्य भक्षयामि वाजे वाजी भूयसं सवितरा प्रसूतातैर्याप उन्नन्तु ते तनों दीर्घायुत्वाय वर्चसे प्रणो यच्छत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी ददातु नः अर्यमणं वरुणग्ं सोमामश्विनं सरस्वती नः सुभगामयस्करत्
तन्नो वातो मयो भुवातु भेषजं तन्माता पृथिवी तत्पिताद्यौः हरिः ओम्। ओ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयमान्यः महर्षि राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः आयोजितायाः शतकाव्य व्याख्यानमालायाः अंगभूतस्य काव्य अर्वाचीन काव्य विमर्श इति कार्यक्रमस्य द्वितीय भागस्य सभापतयः अस्माकं समेषां गुरवः भारतमातुः योग्यपुत्रेषु अन्यतमाः विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः बहूनां कुलपति विश्वविद्यालयानां कुलपतिचराः वाग्मिनः आशुकवयः प्रसिद्धाः आलङ्कारिकाः आचार्याः हरेकृष्ण सत्पथी महोदयाः भवन्तः जानन्ति ते अस्य कार्यक्रमस्य केवलं सभापतयः तेषाम् आशीर्वादेन तेषां प्रेरणया अयं कार्यक्रमः प्रचलति। कार्यक्रमस्य आदौ महोदयानां चरणकमलं नतिततिः विनिवेदयामि। अपि च अस्माभिः ये अपरे अस्माकं समेषां गुरवः शास्त्रेषु कृतभूरि परिश्रमाः न केवलं साहित्यशास्त्रेषु अलङ्कारेषु योगशास्त्रेऽपि ये भवन्ति महान्तः विद्वान् आशुकवयः भवन्तः सर्वे शृण्वन्ति जानन्ति झटित्येव ते कविता माध्यमेन अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्ति। ते अस्माकं समेषां प्रातस्मरणीयाः गुरुचरणाः तेषामपि अत्र कार्यक्रमस्य प्रारम्भे स्वागतं करोमि अहम् अपि च तेषां चरणवन्दनं करोमि। तेषाम् आशीर्वादः वर्तते यद्यपि ते वर्षीयांशः ते अस्माकम् आमन्त्रणं स्वीकृत्य अस्माभिः सह प्रतिरविवासरं संयोजिताः भवन्ति स्वागतं कुर्वन्ति। सुन्दरेण मधुरेण संस्कृतश्लोकेन उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्ति इति हेतोः व्यासश्री परिवार पक्षतः तेषामपि अहम् अत्र स्वागतं विदधामि। अद्य ये भवन्ति अस्माकम् आधारपुरुष ते भवन्ति लक्ष्मीकान्त षडङ्गी महोदयः। तत्र पूर्व मेदिनीपुरे अवस्थितस्य YS पारा महाविद्यालयस्य एसोसिएट प्रोफेसर रूपेण कार्यं अपि च संस्कृत विभागस्य ते विभागीयाः मुख्याः भवन्ति। अस्माकम् आमन्त्रणं स्वीकृत्य ते अद्य अस्माभिः सह संयोजिताः सन्ति। तेषाम् अद्य विषयः वर्तते भवन्तः यथा श्रुतवन्तः रामभद्र आचार्य कृतिषु गवेषणाधारा अस्मिन् विषये ते अद्य आलोचनं करिष्यन्ति इति हेतुः तेषामपि व्यासश्री परिवार पक्षतः अहं साधुवादं कृतज्ञताम् अभिनन्दनं चाहमि। पुनश्च अद्य जे अस्माकं कार्यक्रमस्य प्रारम्भे मङ्गलाचरणं कृतवन्तः ते अस्माकं समेषां परिचिताः कनिष्ठ भ्रातरः दुर्गाशरण महोदयाः। इदानीं ते शृङ्गवेरीपुरे ततः सन्ति। प्रति रविवासरं कार्यक्रमस्य प्रारम्भे मङ्गलाचरणं कुर्वन्ति। तेषामपि व्यासश्री परिवार पक्षतः स्वागतं करोमि अपि च कृतज्ञता व्याहरामि। अत्र अस्माकं गुरवः सन्ति प्रमोदचन्द्र मिश्र महोदयाः सन्ति। ते औपचारिकरूपेण अत्र ये उपस्थिताः सन्ति तेषां समेषां स्वागतं करिष्यन्ति। इदानीम् अहम् अनुरुन्धे आचार्य महोदयान् प्रमोदचन्द्र मिश्र महोदयान् ते अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्तु इति आचार्यः। चतुर्मुखं भोज वनहंस वधुर्मम
मानसे राजतं नित्यं सर्वशुक्ला सरस्वती। परमवन्दनीयाः अध्यक्ष महोदयाः, उपस्थिताः व्यासश्री परिवारस्य सर्वे सदस्याः, अद्य महतः आनन्दस्य विषयः तत्र अहं मन्ये कारणत्रयम्। भवन्तः चिन्तयन्ति कारणत्रयम् इति किम्? प्रथमं कारणं भवति संस्कृतस्य अपूर्वः कश्चित् कार्यक्रमः प्रति रविवासरं जायते, अद्य तथा भवति। समग्र विश्वस्य या प्राचीनतमा भाषा तया भाषया प्रति सप्ताहं कार्यक्रमः अयं तावत् महतः प्रथमस्य प्रमोदस्य विषयः। द्वितीयः प्रमोदः कः? द्वितीयः आनन्दः कः? द्वितीयः आनन्दः भवति यत् अद्य येषां महर्षीणां काव्यानां विषये आलोचना क्रियते, वन्दनीयाः रामभद्राचार्याः समग्र विश्वस्य संस्कृत वाङ्मयस्य यदि परम वन्दनीयाः केऽपि महर्षयः स्युः ते भवन्ति रामभद्राचार्याः। तेषां कण्ठतः अनर्गला संस्कृत भारती यदा निस्सरति तदा तां यः शृणोति स जानाति कीदृशोऽयं महाकवि प्रवरः महान् व्याख्याकारः तथा संस्कृत भाषायाः परम सुरक्षकः भारतीय संस्कृतेः संरक्षकः। एवं भूतो विद्वान् न भूतो न भविष्यति। पुनश्च तृतीयः आनन्दस्य विषयः यत् व्यासपीठ पक्षतः अयं कार्यक्रमः क्रियते, यस्मिन् व्यासपीठे वयं पश्यामः यथा कालं कार्यक्रमः प्रारभते एवं गंभीरश्च विषयः आलोचनापथे अवतरति। प्रति रविवासरं परमानन्दस्य विषयः अस्माकम् अध्यक्षवर्याः आचार्याः हरे कृष्ण सत्पथि महोदयाः विश्वविश्रुताः वाग्मिनः संस्कृतस्य कृते यदि स्वरं वयं श्रोतुम् इच्छामः तदा तेषां कण्ठतः सर्वेषाम् अभिलाषः भवति वारं वारं श्रोतुं। तादृशाः विद्यालयाः कुलपतिचराः अस्माकम् अत्र अध्यक्षतां कुर्वन्ति। कार्यक्रमस्य प्रथे तेषां वयं स्वागतं कुर्मः। श्री हरे कृष्ण विदुषाम् अध्यक्षाणां विपश्चितां सादरं स्वागतं कुर्वे व्यासपीठे विवेकिनां। व्यासपीठे एवं भूतानां वाग्मी प्रवराणां वयं आदौ स्वागतं कुर्मः। अस्माकम् अयम् आनन्दः। एवं भूताः धन्विनः विद्वत् प्रवराः अस्माभिः सह सन्ति। यद्यपि सः महान्तः कार्यव्यस्ताः तथापि समयं कृत्वा संस्कृतस्य कार्यक्रमः प्रति रविवासरं प्रचलति। यत् किमपि भवतु अहम् आगमिष्यामि, तदर्थं कृपया ते समागताः। अतः तेषां व्यासपीठे वयं स्वागतं कुर्मः। अध्यक्षवर्याणां कुलपतिचराणां आचार्य हरे कृष्ण सत्पथि महोदय। पुनश्च भवन्तः जानन्ति तेषां ग्रन्थानां विषये वयम् आलोचनाम् अत्र विधास्यामः। ते भवन्ति केते? श्रीमन्तः रामभद्राचार्याः। अतः तेषां पादतले आदौ प्रणतिः अवश्यं विधातव्या। श्रीमतां रामभद्राणाम् आचार्याणां सुमेधां कवीनां पादपद्मेन प्रणतिः प्रीतिपूर्वा। तादृशानां विद्वद्धौरेयाणां पादपङ्क प्रणामं आदौ समर्पयामि। पुनश्च जे मुख्यवक्तृरूपेण आगच्छन्ति लक्ष्मीकान्त षडङ्गिनः, तेषां वयं स्वागतम्। आयुष्मतां मतिमतां ज्ञानमार्गेऽभिराम
सस्नेहं स्वागतं कुर्वे लक्ष्मीकांत षडंगिनां वयं स्वागतं कुर्मः। समन्वयक वर्ज्याः सन्ति बुद्धेश्वर षडंगिनः कदा दिनं आयाति कदा रात्रिः आयाति तेषां इति वयं जानीमः। निरन्तरं व्यासपीठस्य समन्वयने जे संलग्ना प्रतिक्षणं यतन्ते व्यासपीठ समुन्नत्यै यतन्ते प्रतिक्षणं सश्रद्धं स्वागतं तेषां बुद्धेश्वर षडंगिनां। वयं पश्यामः अस्माकं कार्यक्रमः मनोहरतां भजते येषां संयोजकानां प्रचेष्टया संयोजकानां महत्कष्टं भवति इति वयं जानीमः। यतः झटिति यः आगच्छति तस्य कृते कथं संयोजनं देयं तदर्थं ते निरन्तरं संलग्नाः यथाकालं समायान्ति कार्यक्रमं च निभालयन्ति। अतः तेषां संयोजकानां प्रशांत कुमार महलानां वयं स्वागतं कुर्मः। कथं प्रशान्तानां कुमाराणां महलानां विनोदेन एते कार्यक्रमं सञ्चालयन्ति। संयोजकानां सदसि स्वागतं शुभचेतसां एतेषां वयं स्वागतं कुर्मः। न केवलं स्वागतं तेन सार्धं सदसि जे समुपागताः सन्ति विद्वांसः प्रारंभतः वयं पश्यामः प्रतिक्षणं वर्धन्ते विद्वांसः यथाकालं आयान्ति। अतः सभास्थलं जे विभुवरेण्याः सुसंगताः सन्ति समादरेण सुस्वागतं स्वागतमत्र तेषां व्यासपीठे शुभभावभूमौ तेषां वयं स्वागतं कुर्मः। सर्वेषां स्वागतं सुस्वागतं। महान् कार्यक्रमः अद्य रामभद्राचार्य कृतिषु किं वैशिष्ट्यं वर्तते एवं भूतानां आचार्याणां नाम स्मरणेन ज्ञातव्यं कार्यक्रमे समायातः तादृशानां विद्वद्वराणां पादपङ्कजे आचार्याणां प्रणतिततिं समर्प्य विरमामि विस्तरात्। जयतु संस्कृतम्। वयं कृतकृत्याः धन्याः। यथा अस्माभिः गुरुपादैः मंगलाचरणव्याजेन उक्तं सर्वशुक्ला सरस्वतीः, तत्र सर्वशुक्ला सरस्वतीः गुरुचरणानां मुखारविन्दे सदैव निवसति। कथम्? यतो हि आचार्याः यत्किमपि वदन्ति तत् सर्वं श्लोकाकारेण निर्गच्छति। इति हेतुः सरस्वती देव्याः यदि कृपा न भवेत् मन्ये एतादृशी कथा तेभ्यो मुखारविन्दात् न निर्गच्छेत्। अस्तु, अतः महोदयानां पुनः एकवारं स्वागतं विदधामि। भवन्तः अद्य अस्माकं यः कार्यक्रमः वर्तते तस्मिन् कार्यक्रमे ये भवन्ति सभापतयः ते कार्यव्यस्ताः सन्ति, तथापि अस्माकम् आमन्त्रणं स्वीकृत्य अस्माभिः सह संयोजिताः सन्ति। ते आदौ कार्यक्रमस्य प्रारम्भे अस्माकं समेषां कृते आशीर्वचनं दास्यन्ति। अपि च अस्य कार्यक्रमस्य यत् उद्देश्यं किमर्थं वयम् एतादृशं कार्यक्रमं चालयामः, अत्र अद्य अस्माकं यः आलोच्य विषयः रामभद्राचार्यः तेषां कृतिषु गवेषणाधारा अस्मिन् विषये ते आलोकपातं करिष्यन्ति, अस्मान् समेषाम् उत्साहवर्धनं करिष्यन्ति। इति हेतुः तेषाम् अत्र आह्वानं करोमि। तेषां चरणयोः नतिततिः विनिवेद्य आचार्यान् प्रार्थयामि ते आशीर्वादपुरस्सरम् अस्य कार्यक्रमस्य उद्देश्यं प्रतिपादयन्तु इति। आचार्य। धन्यवादाः प्रशान्त महला महोदयाः। अस्माकं परमपूज्याः उपदेष्टारः कवयः यशस्विनः आचार्याः प्रमोदचन्द्र महोदयाः बुद्धेश्वर षडंगी महोदयाः ते तु अस्माकं सूत्रधाराः एव भवन्ति। अत्र संयुक्ताः व्यासश्री परिवारस्य बहवः सदस्याः वरिष्ठाः प्रवीणाः तरुणाः
सर्वेभ्यः नमो नमः। अस्माकम् एतादृशस्य कार्यक्रमस्य यत् लक्ष्यं विद्यते तत् लक्ष्यं तु सर्वे विदितमेव। अस्माकं लक्ष्यं तु तदेव विद्यते। न केवलं प्राचीनकवीनां कृतिषु अनुशीलनम् अनुसन्धानं पर्यवेक्षणं वा अनुशीलनं वा अध्ययनम् अस्माभिः कर्तव्यम्, अपि तु आधुनिक साम्प्रतिक युगे जे कवयः विद्यन्ते, जे दार्शनिकाः, जे वाग्मिनः पंडिताः, तेषु कृतिषु यदि अनुसन्धानं क्रियेत तर्हि अस्माभिः तुलनात्मकम् अध्ययनं कर्तुं शक्यते। संस्कृतस्य धारा एव गङ्गायाः धारा। गङ्गायाः धारा यथा कथंचित् कदापि कुत्रचित् अपि व्याहता न भवति, तथैव सहस्रवर्षेभ्यः प्राक् इयं या धारा संस्कृतस्य धारा प्रवहमाना अस्ति, सा साम्प्रतिक युगे अपि कथम् अविघ्नतया एव अविच्छिन्नतया एव अग्रे सरति तद् विषये अस्माभिः अत्र आलोचनं क्रियते। एतस्मिन् प्रसंगे अस्माभिः बहवः आधुनिकाः कवयः, यशस्विनः रचनाकाराः, साहित्यकाराः आलोचिताः, जे अस्माकं करिष्ठाः विद्यार्थिनः अनुसन्धातारः सन्ति, तेपि तेषाम् अनुसन्धानस्य धारा, अनुसन्धानस्य गतिः कीदृशी भवेत् तदर्थम् अस्माकं ये पुरुषाः आगच्छन्ति ते स्वकीय उपभाषणे सम्यक्तया एव उपस्थापयन्ति। अद्य अस्माकं तादृशः एकः आधारपुरुषः, यः रामभद्राचार्याणां कृतिषु अनुसन्धानस्य धारा, गवेषणायाः धारा इति विषयम् आधारीकृत्य स्वकीयम् उपस्थापनम् उपस्थापयिष्यति। सुहृदः, येषां विषये अद्य वयम् आलोचनां करिष्यामः ते असामान्याः अलौकिकाः पुरुषाः भवन्ति। ते भवन्ति गुरवः, विश्वगुरवः एव ते भवन्ति। ते जनाः कथयन्ति ते तु आश्रमे सम्प्रति तपस्यां कुर्वन्ति। कविर्मनीषी परिभु स्वयंभुः इति कवेः यत् लक्षणं वेदेषु विद्यते, यदि तत् लक्षणं कुत्रचित् सम्यक्तया संगच्छते तर्हि तादृशः कविः भवति ब्रह्मा, तादृशः कविः भवति व्यासः, तादृशः कविः भवति वाल्मीकिः, तादृशः कविः भवति कालिदासः, तादृशः कविः भवति जगद्गुरु रामभद्राचार्यः। चित्रकूटाश्रमे स्थित्वा बहूनि काव्यानि रच्य भगवतः मर्यादा पुरुषोत्तमस्य श्रीरामचन्द्रस्य परम पावन चरण कमलयोः विनिवेद्य अपूर्वां शान्तिमेव न केवलं स्वयं प्राप्नोति परन्तु जगतः कल्याणार्थं, जगतः एव शान्त्यर्थम् अहर्निशं प्रदत्तमानाः विद्यन्ते। ते भवन्ति जगद्गुरवः रामभद्राचार्य महोदयाः। मर्यादा पुरुषोत्तमस्य अवतार सदृशाः इति केचन कथयन्ति। तत्रैव रामचन्द्रस्य स्थाने स्थित्वा रामचन्द्रस्तु महान्, स एव महान् कविः, महान् साहित्यकारः, रचनाकारः, राजा, सुशासकः, प्रशासकः। तथैव अस्माकं विश्वविद्यालयस्य तैव भवन्ति कुलाधिपतयः। ते विश्वविद्यालयः तेषामेव सर्वश्रेष्ठ रचना भवति। तथैव तेषां तत्र ये पठन्ति ते तु तेषाम् अनुग्रहेण एव सर्वे जनाः पठन्ति। तेषां कृते सर्वविधा व्यवस्था एव जगद्गुरु रामभद्राचार्यैः कृता। अतः एकदा तेषां यः स्वरः, सः स्वरः आध्यात्मिकतायाः स्वरः, सः आत्मिकतायाः स्वरः, सः स्वरः लालित्यस्य स्वरः, माधुर्यस्य स्वरः,
हनुमतः ते तु महान्तः भक्ताः भवन्ति। रामचन्द्रस्य महान्तः अनुजायिनः भवन्ति। हनुमान चालीसा पठन काले तेषां यथा तेजः निर्गच्छति, अंतःकरणस्य चेतना यथा बहिरागच्छति, तया चेतना द्वारा तया चेतनया शरीरे उद्भवः भवन्ति। तस्य कश्चन अपूर्वः अलौकिकः आलोकः आनन्दः एव निस्सरति, येन आनन्देन आलोकेन समग्रं विश्वमेव भासितं भवति। यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिम्। एते भवन्ति तथैव यत्र यत्र रघुनाथस्य सुशासकस्य स्नेहं दयां च सौख्यं च यदि वा जानकीमपि तत्र जनानाम् एव साहाय्यार्थं स्नेहं यदि रामचन्द्रः कथयति यत् किमपि त्यक्तुम् अहम् इच्छामि, प्रजानां मंगलार्थं यत् किमपि त्यक्तुम् अपि अहम् इच्छामि, तथैव तः सर्वश्रेष्ठः त्यागिनः सर्वं विहाय केवलं समाजस्य आध्यात्मिकतायै उन्नतै सर्वदा एव यतमानाः विद्यन्ते। अत्र एतदेव कथयितुम् इच्छामि यत् यदा साहित्ये आध्यात्मिकता एव आधारशिला भवति, तत् साहित्यं वा तत् काव्यं कालजयी भवति। अस्माकं जगद्गुरु रामभद्राचार्य महोदयानां सर्वासु कृतिषु या अंतःसलिला फल्गु इव प्रवहमाना दृश्यते, सा तु अदृश्या एव, किन्तु व्यञ्जनया एव गम्या भवति। सा भवति आध्यात्मिकता, सा भवति आत्म परमात्मनोः मिलनार्थं या शरणिः अस्माभिः आवश्यकी, जस्य मार्गस्य आवश्यकता विद्यते, तादृशः मार्गः एव जगद्गुरु रामभद्राचार्यैः स्वकीयासु कृतिषु एव अवलम्बिता। अतः आगच्छन्तु सर्वे वयं शृण्मः, तदनन्तरम् आलोचनं कुर्मः, यथा तेषां कृतीनाम् उपरि अनुसन्धानं वयं कर्तुं शक्यमाः भवामः। तदर्थम् अद्य ये विद्यार्थिनः ये अनुसन्धातारः संयुक्ताः भवन्ति तेपि प्रयत्नं कुर्वन्तु। कुतः यदि तेषां कृतिषु अनुसन्धानं क्रियते तर्हि साम्प्रतिक समाजे आध्यात्मिकतायाः एव परिप्रकाशनं भविष्यति। यदा आध्यात्मिकतायाः परिप्रकाशनं स्यात् तदा सर्वेषां किमपि चेतनायाः परिप्रकाशनम् एव अवश्यं भविष्यति। ते भगवतः रामचन्द्रस्य प्रसादेन आशीर्वादेन महान्तः कवयः एव सञ्जातः। शंकराचार्येण यथा उक्तं कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी, तत्र कदा सः सुयोगः मम कृते आगमिष्यति, कदा काले मातः कथय कलिता लक्तकरसं पिबेयं विद्यार्थी। विद्यार्थी भूत्वा एव भगवत्याः जनन्याः चरणोदकं कदा अहं पास्यामि, तदा अदा स एव कालः रामभद्राचार्याणां कृते स एव सुजकः भगवत्या एव दत्तः। सः यद्यपि ज्ञानिनः तथापि आजीवन विद्यार्थिनः आजीवन साधनारताः एव भवन्ति। तेषां काव्यं कालजयी काव्यानाम् उपरि येषां काव्यानां पुनरेकवारं कथयामि, आधारशिला भवति आध्यात्मिकता। आत्म परमात्मनोः मिलनार्थं यत्र रहस्यमेव वर्णितम् अस्ति, तेषां काव्यानाम् अध्ययनेन अस्माकं महान् आनन्दः भविष्यति। आनन्दः अलौकिकः आनन्दः एव काव्यस्य सर्वश्रेष्ठं लक्ष्यं भवति। अतः मम्मटेन उक्तं काव्यं जशसे अर्थकृते व्यवहारविते शिवेतरक्षतये सद्यः परनिर्वृत्तये। आनंद यथा तुलसीदासः कथयति स्वान्तः सुखाय सर्वेषां सुखाय एव तुलसी रामायणम् उद्दिष्टं भवति। तथैव न केवलं तेषां
काव्य रचना द्वारा कृति द्वारा ते स्वयमेव आनंदम प्राप्नुवन्ति अपितु अस्मभ्यं सर्वेभ्यः ते आनंदम वितरन्ति। आनंदस्य अवतार स्वरूपः मर्यादा पुरुषोत्तम रामचंद्रस्य एव आशीर्वादेन महीयांशः जगद्गुरवः रामभद्राचार्यः अस्माकं सर्वेषामेव नमस्याः प्रणम्याः अभिनन्दनीयाः अभिवन्दनीयाः आगच्छन्तु सर्वे तेषां चरणकमलयोः प्रणिपातं विनिवेद्य तेषां कृतीनाम् उपरि आलोचनां कृत्वा समग्र भारतवर्षे कथं विश्वस्मिन्नपि विश्वे गवेषणायाः एकां नूतनां धारामेव सृजामः तेन सर्वे आनन्दं प्राप्स्यन्ति। आध्यात्मिक बलेन सर्वे बलिनः भविष्यन्ति इति उक्त्वा पुनरेकवारं ये अद्य उपस्थिताः सन्ति संयुक्ताः विद्यन्ते विशेषतः ये आधार पुरुषाः ते तु महान्तः विद्वांसः लक्ष्मीकान्त षडङ्गी महोदयाः अस्माकम् आचार्याः ते रामभद्राचार्य महोदयानां कृतिषु गवेषणाधारा इति विषयम् आधारीकृत्य स्वकीयं व्याख्यानम् उपस्थापयिष्यन्ति। ते तु तद्विताः एव भवन्ति विशेषज्ञाः एव भवन्ति। तेभ्यः अपि पुनरेकवारं साधुवादं विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्कारः। वयं कृतकृत्याः आचार्याः तथा भवन्तः अस्माकं व्यासश्री परिवारस्य अस्य कार्यक्रमस्य किं तावत् लक्ष्यं वर्तते तत्सर्वं भवद्भिः सुष्ठुतया प्रतिपादितं। न केवलं प्राचीनकवीनां रचनायाम् उपरि गवेषणा कर्तव्या अपि च अर्वाचीनकवीनां रचनासु अपि गवेषणा कर्तव्या। तेन किं भविष्यति, अस्माकं प्राचीनकवीनां का चिन्ता, तत्र कीदृशी रचनाशैली आसीत्, इदानीम् अर्वाचीनकवीनां तत्र का चिन्ता, कीदृशी रचनाशैली वर्तते, अनयोर्मध्ये तुलनात्मकं गवेषणाकार्यं वयम् अनेन कर्तुं पारयामः इति हेतोः भवन्तः सम्यक् उक्तवन्तः अस्माकं कार्यक्रमस्य लक्ष्य विषये। इति हेतोः कार्यक्रम पक्षतः व्यासश्री परिवार पक्षतः भवतां चरणकमलयोः साधुवादं कृतज्ञतां प्रणतिततिः विनिवेदयामि। भवन्तः जानन्ति अस्माकं ये समन्वयकाः भवन्ति तेषां विषये अस्माकम् आचार्याः उक्तवन्तः। तेषां समीपे काचित् शक्तिः वर्तते, यथा हंसस्य समीपे शक्तिः वर्तते जलमिश्रितेषु जलमिश्रितं दुग्धं पृथक् कर्तुं हंसः एव पारयति। तथैव अस्माकं समन्वयकाः तेषां समीपे अस्माकं भारतवर्षे ये तावत् विद्वांसः सन्ति कस्य समीपे के गुणाः सन्ति ते सम्यक्तया जानन्ति। कस्मिन् विषये ते कथयितुं समर्थाः भवन्ति, कस्मिन् विषये के कार्यं कुर्वन्ति, आधुनिक साहित्ये के कार्यं कुर्वन्ति, अस्मिन् विषये यथा चित्रगुप्तः सर्वं तथ्यं गुह्यति तथैव अस्माकं समन्वयकाः सर्वविधः भवन्ति। भवन्तः जानन्ति छात्राणां कृते ते दत्तप्राणाः, छात्राणां कृते सदैव ते यतमानाः भवन्ति। अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः उक्तवन्तः रात्रौ भवतु दिवसे भवतु यत्र यदा कदा वा भवतु ते सदैव चिन्तयन्ति छात्राणां कथम् उपकारः भविष्यति। इति हेतोः अद्य ते एतादृशं विदुषं तत्र चयनं कृतवन्तः जे अस्मिन् रामचन्द्र भद्राचार्य कृतिषु ते कार्यं कृतवन्तः, गवेषणामपि कृतवन्तः। इति हेतोः महत् सौभाग्यम् अस्माकम् इदानीं लक्ष्मीकान्त षडङ्गी महोदयाः ते कथयिष्यन्ति रामचन्द्र भद्राचार्य कृतिषु गवेषणाधारा अस्माकं सभापतयः यद् किमपि उक्तवन्तः कीदृशाः इमे कवयः, कथं तेषां काव्येषु आध्यात्मिकी चेतना दृश्यते, अस्मिन् विषये वयं सर्वे शृणुमः। इदानीम् अहम् अनुरुन्धे तत्र लक्ष्मीकान्त षडङ्गी महोदयान् ते कृपया तेषां विषयम् उपस्थापयन्तु इति। आचार्य। स्वस्ति पन्था मनोचरेम सूर्याचन्द्रमशाविव पुनर्दगता घ्नता जानता संगमे महि समानुमन्त्रा समिति समानि
समानं मनः सचित्तमेषां समानं मन्त्रम् अभिमन्त्रेव समानेन वो हविषा जुहोमि। नमो सर्वेभ्यः। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रीय व्यासायन ट्रस्ट परिचालिते अस्मिन् व्यासश्री परिवार पक्षतः प्रायोजिते शतकाव्य व्याख्यान कार्यक्रमे समुपस्थिताः सर्वेपि सुप्रसिद्धाः कवयः विद्वांसः मम साक्षात् गुरवः आचार्याः शोधछात्राः छात्राश्च। अत्र समुपस्थितान् सर्वान् अपि अहं यथोचितं सम्मानं श्रद्धां च विज्ञाय महाकवि रामभद्राचार्य काव्येषु गवेषणाधारा इति शीर्षकम् उपजीव्य स्वानुभवं प्रकटयितुम् इच्छामि। यद्यपि एतादृशस्य गुरुदायित्वस्य कृते अहम् असमर्थः सर्वथा, तथापि गुरुजनानां ज्येष्ठभ्रातृकल्पानां प्रोफेसर डॉक्टर बुद्धेश्वर षडंगी महाशयानां तथा च डॉक्टर जगमोहन आचार्य महाशयानां च आदेशं परिपालयितुं कामः अहं केवलं समुद्यतोऽस्मि। अतः गच्छतः स्खलनं क्वापि भवत्येव प्रमादतः इति न्यायेन मम दोषत्रुटयः मार्जनीयाः इति मे प्रार्थना। मनसि मे आनन्दोऽपि अस्ति यत् अद्य यस्य काव्यस्य उपरि मया गवेषणा विहिता तस्यैव महाकवेः रचितकाव्यानाम् उपरि किञ्चित् कथयितुं मम कृते महान् सुयोगः अवसरः प्रदीयते व्यासश्री परिवार पक्षतः। अतः मणोवज्र समुत्कीर्णे सूत्रस्य इव अस्ति मे गतिः इति न्यायेन ममापि शोध विषयस्य भार्गवराघव्यम् इति महाकाव्यस्य उपरि किञ्चित् वक्तुं कामोऽपि सुयोगः स्यात् इति मम आशा वर्तते। वयं सर्वे जानीमः व्यासश्री परिवारः संस्कृतस्य प्रचाराय प्रसाराय च सुदीर्घ कोरोना कालात् ततः पूर्वमपि शतकाव्य व्याख्यानमाला माध्यमेन गवेषणाधारा माध्यमेन पत्र पत्रिका प्रकाशन माध्यमेन चर्चासत्रादीनां समनुष्ठानेन च निरवच्छिन्नः प्रयासः करोति। यस्य परिवारस्य प्रमुखाः सन्ति प्रोफेसर डॉक्टर शतपथी महाभागाः, प्रोफेसर मिश्र महाभागाः, मम साक्षात् एते गुरवः, पुनश्च प्रोफेसर षडंगी महाशयाः, प्रोफेसर प्रशांत कुमार महाला महाशयाश्च। एते निरन्तरं स्वकीय प्रयासेन सततं जागरूकाः सन्तः संस्कृत जगतं सदा आलोकयन्ति। अतः सर्वादौ व्यासश्री परिवारं मम पक्षतः अस्माकं महाविद्यालयस्य संस्कृत विभाग पक्षतः आन्तरिकं साधुवादं कृतज्ञतां च विज्ञापयामि। पुनश्च जेषाम् आचार्याणां सकाशात् जेषां मार्गप्रदर्शनेन वा अहम् एतादृशस्य महाकवेः काव्यस्य उपरि शोधकार्यं कर्तुं समर्थः जातः तान् परं ब्रह्म सदृशान् श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य तत्कालीन साहित्य विभागीय मुख्यान् प्रोफेसर डॉक्टर ब्रजकिशोर नायक महाशयान् अहं सम्प्रति मनसा स्मरामि, प्रणामं च विनिवेदयामि। वास्तव दृष्ट्या अस्माकं साहित्य विभागस्य कृते तु तदानीन्तन समय एव स्वर्णिम समय आसीत् इति मम अभिप्राय। यदा प्रोफेसर शतपथिनः समारभ्य प्रोफेसर धळ महाशयाः साक्षात् चतुर्धा मूर्तयः रराजन्ते स्म। यद् भवतु नाम इदानीं प्रकृतम् अनुसर्तुम् इच्छामि। सम्प्रति एकविंश शतकस्य अर्वाचीन संस्कृत कविषु महाकवि रामभद्राचार्य इति महाकवि रामभद्राचार्यस्य गवेषणा महाकवि रामभद्राचार्यस्य कृतिषु गवेषणाधारा इति शीर्षकम् उपजीव्य आलोचयामः। साम्प्रतिककाले प्रत्यहं सामाजिक गणमाध्यमेषु
बहुचर्चित असौ महाकविः कदाचित् श्रीरामस्य कथा प्रसंगे कदाचित् श्रीरामचरित मानस कथा प्रसंगे वा कदाचित् श्री हनुमान चालीसा प्रसंगे कदाचित् सर्वोच्च न्यायालयस्य कश्चित् विवाद प्रसंगे कदाचित् प्रधानमंत्री मोदिना सह पुस्तक उन्मोचन प्रसंगे वा परिदृश्यते अयं महाकविः। असौ न केवलं महाकविः किंच यस्य वैदुष्य प्रसंगे संक्षेपेण यदि वक्तुं शक्यते तर्हि एते भवन्ति श्रीमद् सीताराम पादपद्म पराग मकरंद मधुव्रत श्री संप्रदाय प्रवर्तक सकल शास्त्रार्थ महार्णव मंदरायमाणः श्रीमद् आद्य जगद्गुरु रामानंद आचार्य चरणारविंद चंचरिकः समस्त वैष्णव अलंकारभूतः आर्ष वाङ्मय निगम आगम पुराण इतिहास सहस्र सन्निहित गंभीर तत्व अन्वेषण तत्परः पद वाक्य प्रमाण पारावार पारिणः सांख्य योग न्याय वैशेषिक पूर्व मीमांसा वेदांत नारद सांडिल्य भक्ति सूत्र गीता वाल्मीकि रामायण भागवत आदि सिद्धांत बोध पुरस्सर समधिकृत से अशेष तुलसीदास साहित्य सौहित्य स्वाध्याय प्रवचन व्याख्यान परम प्रवीणः सनातन धर्म संरक्षण धुरीणः चतुराश्रम चातुर्वर्ण्य मर्यादा संरक्षण विचक्षणः अनादि अवच्छिन्न सद्गुरु परंपरा प्राप्त श्रीमत् सीताराम सभक्ति भागीरथी विगाहन विमलीकृत मानसः श्रीमद् रामचरित मानस राजमरालः सततं शिशुरूपेण राघव लालन तत्परः समस्त प्राच्य प्रतीच्य विद्या विनोदित विपश्चित राष्ट्रभाषा गिर्वाण वाणी महाकविः विद्वन मूर्धन्यः श्रीमद् राम प्रेम साधनाधनः शास्त्रार्थ रसिक शिरोमणिः विशिष्ट अद्वैतवाद वादानुवर्ती परमहंसः परिव्राजक आचार्य त्रिदंडी वर्यः श्रोत्रिय ब्रह्मनिष्ठः प्रस्थानत्रयी भाष्यकारः उत्तर प्रदेशस्थ जगद्गुरु रामभद्राचार्य विकलांग विश्वविद्यालय चित्रकूटस्य जीवन पर्यंत कुलाधिपतिः श्री वाणी पुरस्कार समलंकृतः वाचस्पतिः महामहोपाध्यायः राष्ट्रपति पुरस्कृतः साहित्य अकादम्या पुरस्कृतः श्री चित्रकूटस्य मंदाकिनी विमल पुलिन निवासी श्री तुलसी पीठाधीश्वरः धर्म चक्रवर्ती श्रीमद् जगद्गुरु रामानंदाचार्यः अनंत श्री समलंकृत स्वामी रामभद्राचार्य महाराजः विजयते तराम इति। महाकवि अयम् उत्तर प्रदेशस्य जौनपुर जनपद अंतर्गत साड़ी खुर्द ग्रामे 50 अधिके ऊनविंशतमे ख्रीष्टियाब्दे जानुवरी मासस्य 14तमे दिनांके जन्म लब्धवान्। अयं कविः बाल्यात् अंधः अपि स्वीय नैसर्गिक अद्भुत प्रतिभया सर्वमेव शास्त्र जातं श्रावं कंठस्थं कृत्वा सर्वत्र लोक समक्षं शास्त्र रहस्य व्याख्यानि तत्परो दृश्यते। दंडिना यथार्थेन उच्यते प्रतिभा नैसर्गिकी च प्रतिभा श्रुतं च बहुनिर्मलम् अबन्धश्चाभियोगस्य कारणं काव्य संपदः किंच न विद्यते यद्यपि पूर्ववासना गुणानुबंधी प्रतिभा नमद्भुतम् श्रुतेन जत्नेन च वा उपासिता ध्रुवं करोत्येव कमप्यनुग्रहम्। अतः कवि यथा क्रांतदर्शी भवेत् तथा तस्य प्रतिभा अपि नैसर्गिकी स्यात्। अन्यथा हठात् आकृष्टानां कतिपय पदानां रचयिता कविः भवितुं न योग्यः स्यात्। अस्मात् उच्यते
प्रचलित वृत्तस्य संस्कृत भाषया केवलं परिणमन मात्रेण एव न भवति महाकाव्यम। महाकाव्यम भवति ध्वनि वक्रोक्ति वैशिष्ट्य मंडितम नूतन अभिप्राय प्रचुर पदगुंफ संबलितम रस छंदो अलंकार रीति वृत्त्यादि प्रयोग रुचिरम किमपि विलक्षणम एव सारस्वतम कवि कर्म। वहाँ इति महाकवेः आशयः, महाकवि रामभद्राचार्यस्य आशयः। अतः कविः यादृच्छिकं कथावस्तु काव्य विषयत्वेन न ग्रहीतुम् इच्छति। कविरयं मुख्यतः व्याकरण शास्त्रं काश्याम् अधीत्य व्याकरण शास्त्रे शोधकार्यं सम्पाद्य परस्मिन् काले नैकान् ग्रन्थान् प्रणीय स्वीयां लोकोत्तर प्रतिभां विदुषां समक्षं प्रदर्शितवान्। इदानीं यावत् कवेः 30 संख्यकाः ग्रन्थाः संस्कृत वाङ्मय भाण्डागारं समृद्धं विदधति इति ह्यः सामाजिक गणमाध्यमे स्वयं कविः कथयति। किंच इतः पूर्वम् 18 भाषा 12 विलासिनी भुजंगत्वेन यद्यपि साहित्य दर्पणकारः श्री विश्वनाथ कविराजः प्रसिद्धिं गतः तथापि महाकवि रामभद्राचार्यस्तु सम्प्रति 22 भाषासु पारदर्शी इति लक्ष्यते। तेन स्वीक्रियते। महाकवि रामभद्राचार्य रचितः प्रत्येकं श्लोकः भाव परिपूर्णः अत्यन्तं रमणीयो वर्ततेतराम्। अयं कविः प्राचीनानां महाकवीनां कालिदासादीनां ग्रन्थानाम् अनुसृत्य तदीय भार्गवराघव्यम् इत्याख्यं काव्यं प्रणीतवान् इति एतस्य काव्यस्य अध्ययनात् ज्ञायते। कालिदासः यथा रघुवंशस्य प्रथमे सर्गे सूर्यवंश प्रसंगे आह को सूर्य प्रभवो वंशः को चाल्प विषया मतिः तितीर्षु दुस्तरंग मोहा दुडुपिनास्मि सागरम। तो अस्य श्लोकस्य अनुरूपं महाकवि रामभद्राचार्योऽपि भार्गव राघवयोः श्री परशुराम श्रीरामयोः वा प्रसंगे आह वाहं मंदमति क्वेमा विशौ भार्गव राघवौ तत्पदाब्ज प्लवः प्रेम्णा तरिष्यामि महार्णवम्। किंच कालिदासेन अपि आह तं सन्तः श्रोतुमर्हन्ति सदसद व्यक्ति हेतवः हेम्नः संलक्ष्यते ह्यग्नौ विशुद्धिः श्यामिकापि वा। अत्रापि रामभद्राचार्येण तत्रैव भार्गव राघवीय उच्यते इदं सन्तः समर्हन्ति महाकाव्यं निषेवितुं रसालस्य रसं नूनं पिको वेत्ति नवायशः इति। एवं वैदर्भी शैल्या वीररसाश्रयेण एकविंश शतके एकविंश सर्गात्मकं एकविंशत्यधिकं एकविंश शतं श्लोक विशिष्टं निर्मितम् इदं महाकाव्यम् अधीत्य सर्वेपि सहृदयाः शतमुखेन कवेः प्रतिभां प्रशंसन्ति। एतस्य महाकाव्यस्य भावः कदाचित् अन्यथा न भवेत्, कदाचित् अन्यथा केनचित् वा न व्याख्यायत इति धिया कविः रामभद्राचार्यः स्वयमेव एतस्य हिंदी अनुवादं कृपाटीका माध्यमेन स्वयं कृतवान्। तेनोच्यते अतः स्वनिर्मिते भार्गवराघवीये सामान्य लोकस्य सुखावबुद्धि व्याख्यां कृपायां कवि रामभद्राचार्यस्तु हिन्द्यां कुतुकात् तनोति। काव्य रचना दिनम् अतिरिच्य अयं महाकविः विकलांगानां शारीरिक अक्षमानां वा कृते एकं विश्वविद्यालयम् उत्तर प्रदेशे चित्रकूटे स्वयं निर्माय तत्र नाना विषयाणां साम्प्रतिकानाम् अध्यापनार्थं सौविध्यं महत् कृतवान् अपि संस्कृतस्य स्नातकोत्तर कक्षायाम् अध्ययनाय बहु सौविध्यं कारयति। अतएव तद्देश सर्वकारः एनं महाकविम् आजीवनं विकलांग विश्वविद्यालयस्य
कुलाधिपति पदे नियुक्तवान्। साम्प्रतम् अयं महाकविः उत्तरप्रदेशस्य चित्रकूटामनि स्थायी रूपेण निवसति, परन्तु विश्वं सर्वतः असौ परिभ्रम्य सनातन धर्म प्रचारे तत्परः दृश्यते। वेद वेदांत रामायण भागवत प्रभृतीनां हिंदू धर्म ग्रंथानां रहस्यं सर्वदा एव असौ जनानां समक्षं सरलया भाषया संगीत द्वारा च प्रकटयति। न केवलम् असौ महाकवि देशभक्तः अपि। साम्प्रतिक समाजे भारतवर्षस्य धर्मविहीन स्वरूपम् अवलोक्य दुःखाभिभूतः असौ कविः देशस्य वास्तविक आदर्श रामराज्य स्वरूपम् अवलोकयितुं चेष्टते। यतोहि तस्य प्रवचनस्य आभिमुख्यं तस्य वक्तव्यम् अस्ति रामो हि राष्ट्रः, राष्ट्रो हि रामः। महाकाव्यस्य दशमे सर्गे राम इति शब्दस्य स्वरूपं प्रतिपादयितुं तेनोच्यते रामः स्वरूपं हि मनुष्यतायाः राष्ट्रस्य वैमंगलनामधेयम्। रामः स्वरूपं हि मनुष्यतायाः राष्ट्रस्य वैमंगलनामधेयम्। स एव हत्वा दशकण्ठमाजौ लोकान् समस्तान् सुखिनो विदध्यात्। अर्थात राम इति शब्दः मनुष्यतायाः द्योतकः भवति। राम शब्दस्य रा इत्यक्षरेण राष्ट्रं, म इत्यक्षरेण मंगलम इति नामधेयं च अवबुध्यते। अदूरे श्री राम युक्ति भी अयोध्या नगरी एव श्री रामचंद्रस्य साक्षात् जन्मभूमि इति प्रमाणयन् भारतवर्षस्य गौरवोज्ज्वलम् इतिहासं संरचयामास। तेनोच्यते भारतवर्षस्य सूक्ष्म रूपः भवति। भारतवर्षमिदं भगवतः स्वरूपं भवति। अतः समग्रमिदं जगत् न भारतवर्षस्य साम्यम् अर्हति। एवं स्वानुभूतिं महाकविः स्वरचिते चंद्रशेखर चरितम् इति ग्रंथे सुरीत्या प्रकाशयितुं कामः उच्यते। दृष्टं विधात्रा न बिभर्ति साम्यं, दृष्टं विधात्रा न बिभर्ति साम्यं, जगत् समग्रं किल भारतस्य तद्भारतात् न्यूनमनेन चक्रे नेमाक्षरं नूनममुष्य नाम। अर्थात यदा विधाता दृष्टवान् यत् समग्रम इदं जगत् भारतस्य साम्यं न भवति, तदा भारतात् अर्धाक्षरं न्यूनं संसारस्य नाम जगत् इति कृतवान्। एवं चतुरस्रं परिलक्ष्यते श्रीमद् रामभद्राचार्य पादानां सारस्वतं क्षेत्रम् 2007 ख्रीष्टाब्दात् समारभ्य 2010 इति ख्रीष्टाब्दं यावत् यदा अहं महाकवेः भार्गवराघवीयम् इति महाकाव्यम् आश्रित्य शोधकार्यं कृतवान्, तदा तु महाकवेः काव्यरचनानां संख्या आसीत् 70 संख्यकाः। परन्तु सम्प्रति महाकवेः काव्यरचना वृद्धिं सम्प्राप्य 30-200 भवति इति स्वयं महाकविः ह्यः दूरवीक्षणे सांबादिकानां साक्षात्कारे स्वीकृतवान्। मया सम्प्रति महाकविना रचितानां केषाञ्चित् काव्यानां नामानि तेषां संक्षिप्त विवरणानि च उच्यन्ते। तत्र सर्वादौ संस्कृत भाषया रचितानि काव्यानि, तस्य प्रकाशन वर्षम् एवं च तस्य टीका ग्रंथस्य नाम मया इदानीम् उच्यते। ततः 1980 ख्रीष्टाब्दे ग्रंथस्य नाम मुकुन्द स्मरणम्, प्रथम भागः द्वितीय भागश्च
अस्य ग्रन्थस्य समुपलभ्यते प्रकाश्यते च। अस्योपरि महाकविना हिंदी अनुवादेन सह टीका ग्रंथ अपि रचिता। ततः 1987 ख्रीष्टाब्दे श्री जानकी कृपा कटाक्ष स्तोत्रम, श्री जानकी कृपा कटाक्ष स्तोत्रम हिंदी अनुवादेन सह महाकविना अयं ग्रंथोपि रचितः। ततः 1991 इति ख्रीष्टाब्दे नारद भक्ति सूत्रम हिंदी अनुवादेन सह अपि महाकविना रचितम् इदं काव्यम्। ततः पुनः 1996 ख्रीष्टाब्दे श्री राघवाभ्युदयम्, श्री राघवाभ्युदयम् एतत्तु नाट्यकाव्यम्। तत्र महाकविना अपि अस्य नाट्यकाव्यस्य उपरि हिंदी अनुवाद विहितः। ततः 1992 इति ख्रीष्टाब्दे श्री रामवल्लभ स्तोत्रम हिंदी अनुवादेन सह। ततः 1995 ख्रीष्टाब्दे श्री चित्रकूट विहार्यष्टकम हिंदी अनुवादेन सह महाकविना रचितः। 1994 ख्रीष्टाब्दे श्री गंगा महिम्न स्तोत्रम एतदपि हिंदी अनुवादेन सह रचितम्। 1997 ख्रीष्टाब्दे श्री भक्ति सार सर्वस्वम हिंदी अनुवादेन सह रचितः अयं ग्रंथः। ततः 1998 ख्रीष्टाब्दे प्रस्थानत्रयी हिंदी अनुवादेन सह सर्वेषामपि उपनिषदाम् उपरि तेन हिंदी अनुवादेन सह प्रस्थानत्रयी उपरि टीका ग्रंथ रचितः। जेषां नामानि ईशावास्योपनिषद, संस्कृत हिंदी राघव कृपाभाष्येन सह केनोपनिषद, संस्कृत हिंदी राघव कृपाभाष्येन सह कठोपनिषद, संस्कृत हिंदी राघव कृपाभाष्येन सह प्रश्नोपनिषद, संस्कृत हिंदी राघव कृपाभाष्येन सह मुंडकोपनिषद, संस्कृत हिंदी राघव कृपाभाष्येन सह मांडुक्य उपनिषद, संस्कृतात् हिंदी राघव कृपाभाष्येन सह छांदोग्योपनिषद, संस्कृतात् हिंदी राघव कृपाभाष्येन सह बृहत् आरण्यक उपनिषद, संस्कृतात् हिंदी राघव कृपाभाष्येन सह ततः ऐतरेय उपनिषद, संस्कृत हिंदी राघव कृपाभाष्येन सह तैत्तिरीय उपनिषद, संस्कृत हिंदी राघव कृपाभाष्येन सह श्वेताश्वेतर उपनिषद, संस्कृत हिंदी राघव कृपाभाष्येन सह ततः एतत् सर्वं ग्रंथं 1998 ख्रीष्टाब्दे महाकविना प्रस्थानत्रयमाश्रित्य एतत् सर्वं रचितं। ततः श्री ब्रह्मसूत्रम 1998 ख्रीष्टाब्दे अपि तेन संस्कृत हिंदी राघव कृपाभाष्येन विरचितं। ततः तस्मिन्नेव ख्रीष्टाब्दे श्रीमद् भगवत गीताम् उपरि संस्कृत हिंदी राघव कृपाभाष्येन सह तेन भाष्यमपि विरचितं। ततः 1996 ख्रीष्टाब्दे महाकवि रामभद्राचार्येण आजाद चंद्रशेखर चरितम् इति संस्कृत काव्यग्रंथः हिंदी अनुवादेन सह रचितः। ततः महाकवे खंडकाव्यानि अपि नैकानि सन्ति। ततः खंडकाव्यानां रचना महाकविना 2003 इति ख्रीष्टाब्दे कुब्जापत्रम् एतत्तु पत्रकाव्यम् अस्य काव्यस्य अपि हिंदी अनुवादः तेन रचितः। ततः 2001 इति ख्रीष्टाब्दे लघु रघुवरम् इति खंडकाव्यम् हिंदी अनुवादेन सह महाकविना विरचितः। ततः 2000 ख्रीष्टाब्दे सरजू लहरी सरोज नदीम् आश्रित्य ततः खंडकाव्यम् महाकविना हिंदी अनुवादेन सह रचितः। 2002 इति ख्रीष्टाब्दे श्री भार्गव राघव्यम् महाकाव्यम् यस्य काव्यस्य उपरि मया शोधकार्य विहितः। एतत्तु संस्कृत महाकाव्य जगति बृहत्त्रयी सम्बलितं काव्यं तत्र 21 संख्यकाः सर्गाः सन्ति। यत्र 21 सहस्रं श्लोकाः अपि सन्ति।
हिंदी अनुवादेन राघव कृपाभाष्येन महाकविना अयं ग्रंथः रचितः। ततः 2004 ख्रीष्टाब्दे भृंगदूतम अपि खंडकाव्यम अत्र हिंदी अनुवादेन सह कविना रचितः। अस्य काव्यस्य पूर्वभागः उत्तरभागश्च अपि उपलभ्यते। ततः 2001 ख्रीष्टाब्दे रामस्तवराज स्तोत्रम इति काव्यस्य हिंदी अनुवादोऽपि स्वयं महाकवि रामभद्राचार्यः। तस्य टीकायाः नाम राघव कृपाभाष्यम। ततः 2002 ख्रीष्टाब्दे श्री राघव भावदर्शनम एतदपि हिंदी अनुवादेन सह। ततः 2004 ख्रीष्टाब्दे गीत रामायणम एतदेव महाकाव्यम। अस्य महाकाव्यस्य अपि हिंदी अनुवादः समुपलभ्यते। 2001 ख्रीष्टाब्दे महाकविना सर्वरोगहराष्टकम हिंदी अनुवादेन सह विहितः। ततः 2001 ख्रीष्टाब्दे चरणपीडाहराष्टकम महाकविना हिंदी अनुवादेन सह अपि रचितः। ततः 2003 ख्रीष्टाब्दे मन्मथारी शतकम काव्यम हिंदी अनुवादेन सह अपि रचितः। ततः 2001 ख्रीष्टाब्दे रघुनाथ शतकम हिंदी अनुवादेन सह महाकविना रचितः। ततः 2002 ख्रीष्टाब्दे श्लोकमुक्तिकम ग्रंथोपि हिंदी अनुवाद संबलितः ग्रंथः। ततः 2002 ख्रीष्टाब्दे संस्कृत गीत कुसुमांजलि 2002 ख्रीष्टाब्दे रामचरण चिन्ह शतकम। 2004 ख्रीष्टाब्दे गणपति शतकम। 2003 ख्रीष्टाब्दे चंडी शतकम। 2003 ख्रीष्टाब्दे अपि राघवेंद्र शतकम। 2003 शतके ख्रीष्टाब्दे आर्जिया शतकम। 2004 ख्रीष्टाब्दे नर्मदाष्टकम। 2003 ख्रीष्टाब्दे श्री प्रपत्यष्टकम। 2003 ख्रीष्टाब्दे नमो राघवाय। 2003 ख्रीष्टाब्दे जानकी चरण चिन्ह शतकम। 2001 ख्रीष्टाब्दे श्री राघव षोडश शतकम। दुखित हम 2001 ख्रीष्टाब्दे श्री राघव षोडशकम न तो षोडश शतकम श्री राघव षोडशकम। ततः 2001 ख्रीष्टाब्दे श्री राघव भावदर्शनम एतत्तु सर्वं ग्रंथम सर्वं काव्यम प्रकाशितं जातम्। अहं तु कथयामि 2010 ततः पूर्वं, परन्तु इदानीं यावत् अपि सर्वे ग्रन्थाः अप्रकाशिताः, सर्वेपि ग्रन्थाः प्रकाशिताः। इदानीम् अप्रकाशिताः ग्रन्थाः ये सन्ति तदानीन्तनकाले तेषां नामानि अपि वक्तुम् इच्छामि। तत्र 1980 ख्रीष्टाब्दे भरतमहिमा इदानीम् अहं मन्ये प्रकाशनं जातम्। 1993 ख्रीष्टाब्दे परम बड़भागी जटायु एते ग्रन्थाः किन्तु हिंदी भाषया कवेः विरचिता ग्रन्थाः। भरत महिमा परम बड़भागी जटायु 1980 ख्रीष्टाब्दे तेन काका विदुर इति हिंदी खंडकाव्यं रचितम्। ततः 1982 ख्रीष्टाब्दे माँ सबरी हिंदी खंडकाव्यम। 1984 ख्रीष्टाब्दे सुग्रीव का अघ और विभीषण का करतूती, सुग्रीव का अघ और विभीषण का करतूती। 1996 ख्रीष्टाब्दे अरुंधति हिंदी महाकाव्यम एतत्तु काव्यम अतत्तु हिंदी महाकाव्यम कवेः प्रसिद्ध महाकाव्यम यथा संस्कृत साहित्य जगति भार्गव राघवम इति प्रसिद्ध महाकाव्यम विद्यते महाकवेः। तथा अरुंधति इति महाकाव्यम महाकवे कृते महत्वपूर्णं ग्रंथम एतस्य कृते महाकविः बहु पुरस्कारमपि प्राप्तम्। अतः 1991 ख्रीष्टाब्दे श्री राघव गीत गुंजन इति हिंदी गीतकाव्यम। ततः 1985 ख्रीष्टाब्दे श्री गीता तात्पर्यम। 1988 ख्रीष्टाब्दे श्री तुलसी साहित्य में कृष्ण कथा एतत् ग्रंथ समीक्षात्मक ग्रंथ कविना रचितः। 1988 ख्रीष्टाब्दे सनातन धर्म की विग्रह स्वरूपा गौमाता
सनातन धर्म की विग्रह स्वरूपा गौमाता इति विषय महाकविना हिंदी ग्रंथ रचितः। ततः 1989 ख्रीष्टाब्दे मानस में सुमित्रा, ततः 1986 ख्रीष्टाब्दे श्री हनुमान चालीसा एतद् ग्रंथ महावीरी व्याख्या सहित कविना रचितः। 1992 ख्रीष्टाब्दे प्रभु करी कृपा पावरी दोन्ही, प्रभु करी कृपा पावरी दोन्ही इति हिंदी काव्यतेन रचितः। 1989 ख्रीष्टाब्दे मानस में तापस प्रसंग, मानस में तापस प्रसंग कविना विरचितः। 1990 ख्रीष्टाब्दे श्री सीता निर्वासन नहीं, श्री सीता निर्वासन नहीं इति विषय में आश्रित महाकविना हिंदी भाषा में आश्रित का गवेषणा कृता। तदेव ग्रंथस्य तस्यैव ग्रंथस्य नाम सीता, श्री सीता निर्वासन नहीं। तथा 2004 ख्रीष्टाब्दे तुम पाप महं करहु निवासा, तुम पाप महं करहु निवासा हिंदी प्रवचन संग्रह महाकवे एतत्तु प्रवचन ग्रंथ। ततः 2006 ख्रीष्टाब्दे अहल्योद्धार अस्य एतत्तु हिंदी काव्यम हिंदी प्रवचन संग्रह महाकवेः अत्र विद्यते। ततः 2005 ख्रीष्टाब्दे श्रीरामचरितमानस इति ग्रंथस्य उपरि भावार्थ बोधिनी हिंदी टीकया सह महाकविना रचिता। ततः 2005 ख्रीष्टाब्दे सीताराम केली कौमुदी, सीताराम केली कौमुदी इति ग्रंथः महाकविना मौलिक ग्रंथ रचितः। ततः अष्टावक्र 2005 इति ख्रीष्टाब्दे अष्टावक्र ग्रंथ इदानीम् अपि तत्र प्रकाशितं जातं मया दृष्टं। ततः सर्वम् एतद् ग्रन्थं प्रकाशितं जातम् इदानीं। ततः 2004 ख्रीष्टाब्दे श्री रास पंचाध्याय विमर्श इति ग्रंथ इदानीं प्रकाशनं जातम्। 2001 ख्रीष्टाब्दे सीताराम विवाह दर्शन इति हिंदी विषय का ग्रंथ। ततः 2002 ख्रीष्टाब्दे हरते भय हनुमान इति ग्रंथ कविना प्रकाशितः। महाकवि रामभद्राचार्य प्रणीत अप्रकाशित ग्रंथानां नामानि इदानीं हनुमत् कौतुकम हिंदी भाषया, कवित्व भंडागारम संस्कृत भाषया, संस्कृत प्रार्थनांजलि संस्कृत भाषया, संस्कृत निबंधाष्टकम संस्कृत भाषया, हिंदू संस्कृत दीपकः, हिंदू संस्कृत दीपकः संस्कृत भाषया। यद्यपि मम इयं गवेषणा 2007 जातः, तथापि अहम् आशां करोमि सर्वम् एतद् ग्रन्थं प्रकाशनं जातं। यतोहि ह्यः एव महाकविः स्वयं कथयति यत् इदानीं यावत् तस्य 30+200 ग्रन्थं प्रकाशनं जातम्। एवं प्रकारेण महाकवेः इदानीं 30+200 ग्रन्थं संस्कृत भाण्डागारं समृद्धं विदधति। एतत् अतिरिच्य रामभद्राचार्येण सम्प्रति अदूरे अतीते अष्टाध्यायी ग्रन्थस्य उपरि वृत्तित्रयं महाभाष्यम् ऐषमः एव 9,000 पृष्ठाङ्क परिमितं 50,000 श्लोक विशिष्टं नवखण्ड विशिष्टं च ग्रन्थं विरचितं, यस्य ग्रन्थस्य प्रकाशनं भारतवर्षस्य यशस्वी प्रधानमन्त्री नरेन्द्र मोदी महोदयेन अस्मिन् वर्षे अक्टोबर मासस्य 27 तारिकायां लोकार्पणं जातम्। महाकवेः कृति समुदायेषु संस्कृतेन रचितं भार्गव राघव्यं, हिंदी भाषया रचितं अरुन्धती इति महाकाव्यं च सर्वोत्तम काव्यद्वयरूपेण परिगणितं। तत्रापि श्री भार्गव राघव्यं श्रीरामचरितम् इति अपर पर्यायं संस्कृत वाङ्मयस्य अमूल्य निधिः इति वक्तुं शक्यते मया। महाकविः भारवी यथा किरातार्जुनो अधिकृत्य किरातार्जुनीयम् इति काव्यं रचयति, तथैव अयं कविः भार्गव राघवौ आश्रित्य अथवा परशुराम श्रीरामौ आश्रित्य भार्गव राघव्यम् इति काव्यं निर्माति। श्रीरामचन्द्रस्य कथावस्तु इतिहास प्रसिद्धम्। एकतः कविः अस्मिन् काव्ये श्रीरामचन्द्रस्य महात्म्यं
जीवनादर्शं च प्रस्तुति। अन्यतः भगवतः अवतारभूतस्य भार्गवस्य परशुरामस्य वा चरित्रं चित्रयति। अस्मिन् काव्ये भार्गवराघवयोः अर्थात् भगवतः अवतारभूतस्य परशुरामस्य अवतारिणः श्रीरामस्य च जीवनवृत्तान्तः मनोहर शैल्याः उपनिबद्धः। भगवतः श्रीरामस्य जा धार्मिक भावना, जा च उदारता, जश्च आदर्शः, जच्च चरितं तत्सर्वं मनोहर शैल्या कविनात्र उपनिबद्धः। भगवतः श्रीरामस्य सर्व सर्वा धार्मिक भावना अत्रैव कविना उपनिबद्धा इति ज्ञातुं शक्यते। क्षत्रिय वंशोद्भवः धीरोदात्तः श्रीरामः महाकाव्यस्य अस्य नायकः। ब्राह्मण वंशोद्भवः परशुरामः अत्र उपनायकः। जनकनन्दिनी सीता च नायिका भवति। दयाविरह अस्य काव्यस्य मुख्यः रसः। करुण, रौद्र, अद्भुतादयः अस्य काव्यस्य अंगरसाः सन्ति। अस्य काव्यस्य पूर्वार्धे नवभिः सर्गैः भगवतः अवतारभूतस्य भार्गवस्य चरित्रं चित्रितं कविना। उत्तरार्धे च 12 सर्गैः श्रीरामचन्द्रस्य महात्म्यं कविना कीर्तितम्। एकविंश शताब्द्यां रचितम् इति हेतोः महाकाव्यम् इदम् 21 संख्याकैः सर्गैः विभक्तं भवति। काव्यस्मिन् महाकवि 33 संख्यकानि छन्दांसि व्यवहरति। तेषु महाकवेः स्वकीय छन्दरचना रीति अपि परिदृश्यते। अत्र काव्ये प्रतिपदं भारतीय संस्कृतेः श्रेष्ठ निदर्शनं प्राप्यते। मानव सेवा, राष्ट्रवाद, सभ्यता, अध्यात्म भावना, धर्मादिषु विषयेषु अत्र ज्ञानं भवति। श्रीराम परशुरामयोः गुण कीर्तन व्याजेन भवार्णव तरणम् एव महाकवेः महाकाव्यस्य अस्य मूल प्रयोजनं भवति इति महाकविना स्वीकृतम्। अतः कथाक्रमै प्रभावादिभिः शास्त्रीय युक्तिभिश्च श्रीरामस्य परमात्मत्वम् अस्मिन् महाकाव्ये प्रतिपादितम्। भार्गवस्य परशुरामस्य तेजः यावत् राघवं प्रविशति तावत्तैव महाकाव्य कथा प्रचलति। अस्यैव महाकाव्यस्य लोकार्पणं राष्ट्रार्पणं वा भारतस्य तत्कालीन यशस्वी प्रधानमंत्री श्री अटल बिहारी वाजपेयी 2000 ख्रीष्टियाब्दे अक्टोबर मासस्य 20 दिनाङ्के स्वकीये वासस्थाने कृतवान्। एतस्य महाकाव्यस्य उपरि सर्वप्रथमतः डॉक्टर बागीश दिनकर महाशयः स्वकीयं गवेषणा कार्यं कृतवान् इति मया ज्ञातम्। यः महाशयः गाजियाबाद स्थिते RSS PG महाविद्यालये एसोसिएट प्रोफेसर रूपेण कार्यरतः आसीत्। तदनन्तरं स्वकीयं शोधपत्रम् एते डॉक्टर बागीश दिनकर महाशयः 2008 ख्रीष्टियाब्दे भार्गव राघव्यं मीमांसा इति शीर्षकाकारेण पुस्तकरूपेण हिंदी भाषया च संपादितम्। ततः पुस्तकमिदं देशभारती प्रकाशनं नवदेहली द्वारा प्रकाशितम्। रामभद्राचार्यस्य तत्र रामभद्राचार्य विकलांग विश्वविद्यालयस्य पाठागारे यदा अहं शोधकार्यस्य कृते क्षेत्रानुसन्धान समये गतः आसीत् मया एतत् पुस्तकं तु तत्रैव लब्धम्। भार्गव राघव्यं मीमांसा यस्य संपादनं डॉक्टर बागीश दिनकर महाशयेन कृतम्। अस्य काव्यस्य उपरि समीक्षात्मकम् अध्ययनं मया श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य अधीने संस्कृत भाषया कृतम्। परवर्ती समये मया अपि विश्वविद्यालय अनुदान आयोग द्वारा प्राप्त प्रकल्पेन शोधकार्यं कृतम्। एतत् शोधकार्यम् आश्रित्य मम प्रायशः 10 शोधपत्राणि विविधेषु UGC KR लिस्टेड पत्रिकासु प्रकाशितानि। तत्र भविष्यकाले अपि मम अयं शोधग्रन्थः पुस्तकरूपेण लोकार्पणं भवेत् इति मे अभिलाषः वर्तते।
सम्प्रति राष्ट्रीय संस्कृत संस्थानस्य नैकेपि शोधछात्राः अस्य काव्यस्य उपरि शोधकार्ये रताः सन्ति इति मया परिलक्ष्यते। इति आनन्दस्य विषयोऽपि यत् भवतु नाम एवं बाल्यात् अन्धः कश्चन महाकवि सो तपसा गुरु शुश्रूषया अध्यवसायन लोकोत्तर प्रतिभया च महापुरुषाणाम् आशीर्वादं संप्राप्य श्रीरामस्य दिव्य अमृत वर्षिण्या कृपया प्लावयित्वा जगदिदं दिव्य महतां च प्रकाश्य सर्वेषां समक्षे प्रकाशयति प्रमाणयति च अनेक संशयोच्छेदी परोक्षार्थस्य दर्शकं सर्वस्य लोचनं शास्त्रं जस्य नास्ति अंध एव सः अनेक संशयोच्छेदी परोक्षार्थस्य दर्शकं सर्वस्य लोचनं शास्त्रं जस्य नास्त्यन्ध एव सः। अतः असौ अंध इति न इति कवेः अभिप्रायः यद् भवतु नाम अहम् इत्येव उक्त्वा पुनरेकवारं गुरुचरणानां समीपे व्यासश्री परिवारस्य समीपे सर्वेषां सदस्यानां समीपे मम प्रणामाञ्जलिं विज्ञाय विरमामि। जयतु व्यासश्री परिवारः, जयतु व्यासश्री जयतु संस्कृतं, जयतु भारतम्। धन्यवादाः आचार्याः। मया आदौ उक्तम् अस्माकं ये समन्वयकाः भवन्ति ते जानन्ति कस्मिन् दिवसे कः विषयः आलोचयितव्यः। अद्य भवन्तः सर्वे जानन्ति इंटरनेशनल डे ऑफ पर्सन्स विथ डिफरेंट डिसेबिलिटीज अद्यः दिवसः वर्तते। जे तावत् विशेषरूपेण सक्षमाः जनाः भवन्ति तेषां कृते अयं दिवसः परिपाल्यते। तत्र अन्तर्जातीय स्तरे अद्य अस्माकं विश्वविद्यालये अपि अयं दिवसः परिपालितः। अस्मिन् प्रसंगे अद्य यः अस्माकं विषयः आसीत् तत्र अयं विषयः पूर्णरूपेण अत्र सार्थक्यं भजते। अपि च अस्माकं ये आधारपुरुषाः ते यथा रामभद्राचार्य विषये आलोचितवन्तः, मन्ये अस्माकं जे तावत् गवेषकाः सन्ति, जे शोधकर्तारः सन्ति, मार्गदर्शकाः सन्ति, तेषां महान् उपकाराय भविष्यति। यतोहि भवन्तः जानन्ति तत्र विशेषरूपेण सक्षमः अर्थात् यद्यपि अस्माकं कविः बाल्यात् अन्धः परन्तु विशेषरूपेण सक्षम नाम तस्य कवित्वशक्तिः कथम् आसीत् तेषां रचनातः वयं ज्ञातुं पारयामः। अस्माकं आधारपुरुषाः सम्यक् रूपेण तत्र प्रतिपादितवन्तः। तेषां जन्म विषये तत्र उत्तर प्रदेशे 1950 जनवरी मासस्य 14 दिनाङ्के तस्य जन्म अभवत्। काश्यां व्याकरणशास्त्रम् अधीतवान्। इदानीं यावत् ते 30-200 ग्रन्थाः रचितवन्तः। अस्मिन् विषये ते उक्तवन्तः तेषां ग्रन्थानां महती सूची अस्माकं आधारपुरुषैः प्रतिपादिता। तत्र 22 भाषासु इमे पारंगताः आसन्। भार्गव राघवीयं महाकाव्यं तस्य प्रसिद्धं महाकाव्यं। यथा कालिदासः तत्र रघुवंशवर्णना प्रसंगे स्वस्य आधमन्यं प्रकटयति, तथैव अत्रापि कवि स्वस्य आधमन्यं प्रकटयति। पुनश्च न केवलं संस्कृत ग्रन्थाः इमे विरचिताः अपितु तेषां ग्रन्थानाम् उपरि ते स्वयमेव हिंदी अनुवादमपि हिंदी अनुवादेन सह कृपाट्टिकया सह ते ग्रन्थाः प्रकाशितवन्तः। तेषां ग्रन्थानां विषये अस्माकम् आधारपुरुषाः तत्र महती सूचिः प्रकाशितवन्तः। तत्र 1980 मध्ये तत्र मुकुंद स्मरणं तत्र भागद्वयेन विभक्तं। श्री जानकी तत्र नारद भक्ति सूत्रम श्री जानकी कृपा कटाक्षम
श्री जानकी कृपा कटाक्षम नारद भक्ति सूत्रम श्री राघव अभ्युदयम श्रीराम वल्लभम पुनश्च तत्र गंगा महिम्न स्तोत्रम भक्तिसार स्तवम एवं प्रकारेण तत्र बहवः ग्रन्थाः अस्माकं कवि रचितवान्। अपि च तत्र खण्डकाव्यानि तेषां रचनासु वर्तते। कुब्जा पत्रमपि एकं पत्रकाव्यं वर्तते। लघु रघुवीरं पुनश्च सरजु लहरी भार्गव जादवीयं भार्गव राघवीयं तत्र यत् महाकाव्यं वर्तते। भृङ्गदूतमपि दूतकाव्यं वर्तते। एवं प्रकारेण तत्र बहूनि काव्यानि कविभिः विरचितानि। अतः अस्माकं व्यासश्री परिवारस्य यद् लक्ष्यं वर्तते, गवेषकाः कस्मिन् विषये गवेषणं करिष्यन्ति, यदि अत्र गवेषकाः अत्र यत् सर्वं श्रुतवन्तः अस्माकं रामभद्र आचार्य कृतिषु यदि ते गवेषणं कर्तुम् इच्छन्ति, तेषां कृते विषयाणाम् अभावः न भविष्यति इति अहं मन्ये। न केवलं संस्कृत भाषया अपि च तत्र हिंदी भाषया तेषां बहूनि काव्यानि सन्ति। अतः अस्माकं आधारपुरुषाणां कृते व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। ते सम्यक् रूपेण सुचारुरूपेण अस्माकं समीपे सर्वं उपस्थापितवन्तः। मन्ये अत्र ये संयोजिताः सन्ति समेषाम् उपकारः भविष्यति इत्यत्र नास्ति सन्देहस्य लेशः। अत्र अस्माभिः सह बहवः विद्वांसः भारतवर्षस्य कोणानुकोणतः संयोजिताः सन्ति। अत्र अस्माकं रायगंज विश्वविद्यालयात् संस्कृत विभागस्य विभागीय मुख्यः अतनु आढ्य महोदयाः संयोजिताः सन्ति। तत्र गंगाधर विश्वविद्यालयतः सुनेली देई महोदयाः संयोजिताः सन्ति। अस्माकं ज्येष्ठ भ्रातृकल्पः गगन चंद्र दे महोदयाः, झारखंडतः गतिकृष्ण पाणिग्राही महोदयाः, डॉक्टर हरिदास सूत्रधर मम शोधछात्रः अत्र अध्यापक रूपेण कार्यं करोति। अत्र हरिश्चंद्र होत्रिपादाः, कौशिक मालाकार महोदयः, लक्ष्मीकांत षडंगी महोदयः अस्माकं तुझे आधारपुरुषाः। मानसी माल, मनोरंजन साहू केरलतः संयोजिताः सन्ति। नारायण नंबोदरी महोदयः, प्रणति मुखोपाध्यायः अस्माभिः सह संयोजिताः सन्ति। पुनश्च अस्माभिः सह संयोजिताः सन्ति अस्माकम् आचार्याः प्रमोद चंद्र मिश्र महोदयः। एतावत् पर्यन्तं ते अस्माकं कार्यक्रमं श्रुतवन्तः इति हेतुः व्यासश्री परिवार पक्षतः तेषां चरण कमलयोः पुनः एकवारं साधुवादं कृतज्ञतां प्रणतिततिं विनिवेदयामि। अस्माकं मातृकल्पः सावित्री सत्पथी महोदयाः संयोजिताः सन्ति। अपि च सुब्रत सरकार इत्यादयः बहवः शोधछात्राः अपि अत्र संयोजिताः सन्ति। तेषां संयोजनेन अयं कार्यक्रमः सफलतां भजते, अत्र नास्ति सन्देहस्य लेशः। पुनश्च आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति अस्मिन् विषये यदि काचित् सूचना स्यात् तर्हि अस्माकं समन्वयकाः अत्र उपस्थापयिष्यन्ति। इदानीम् अनुरुन्धे समन्वयक महोदयान् ते किमपि कथयन्तु इति। आचार्य। धन्यवादाः। अस्माकं प्रशांत कुमार महला महोदयाः अपि बहु श्रमं कुर्वन्ति। किमर्थमिति कृते यदा तु अस्माकम् आधारपुरुषाः यत्किमपि उपस्थापयति कदाचित् विस्मृतिर्स्यात् इति तत्र पूर्वोऽभ्यासः इति सूत्रानुसारेण पुनश्च अभ्यासं कारयन्ति। एतदर्थं तेपि धन्यवादाः। वस्तुतः यदा प्रथमतया एव श्रवणं क्रियते तदा तु केवलमेव स्मृतिमध्ये आगच्छति, किन्तु द्वितीयवार श्रवणं यदा क्रियते तदा तु तत्तु तत्र लिपिबद्धं भवति। एतदर्थं तेषाम् अयमेव प्रयासः महान्। अस्माकं लक्ष्मीकान्त षडंगी महोदयाः तु युवानः गवेषकाः, प्रायशः तेषां गवेषणाकार्ये रतिः संलक्ष्यते। रामभद्राचार्यस्तु इदानीं भारतस्य कविवरेषु आध्यात्मिक मार्गस्य सत्पुरुषेषु सत्सु अन्यतमः। तेषां
कृतिषु गवेषणं जनाः कुर्वन्ति। इदानीम् अपि च बहवः विषयाः इदानीं रिक्ताः सन्ति, यत्र तु गवेषकाः कर्तुं समर्थाः भविष्यन्ति। विगतदिवसे अस्माकम् एका सभा तत्र रामकृष्ण मिशन नरेन्द्रपुर मध्ये जाता, यत्र अरविन्दस्य भवानी भारती महर्षिः अरविन्दघोष भवानी भारत काव्यमस्ति, तस्य काव्यस्तुनात्मकमध्ययनं भारत भारत इति ग्रन्थविशेषः अस्ति। पुनश्च बङ्किमचन्द्रस्य आनन्दमठ न तावत् ग्रन्थद्वयोः एव तुलनात्मकमध्ययनं, किन्तु समानकथावस्तु युक्तानि यदि काव्यानि सन्ति तत्र काव्यत्रयस्य काव्यचतुष्टयस्य वा एकत्रीकृत्य एकमेव गवेषणविषयं स्वीकृत्य गवेषणं कर्तुं वयं पारयामः। तथैव लक्ष्मीकान्तसरङ्गी महोदयेन या सूचना प्रदत्ता तया सूचनया वयं तु रुद्धिमन्तः सर्वे। अस्माकं यत् लक्ष्यम् अस्ति तदपि परिपूरितं जातम्। अतः लक्ष्मीकान्तसरङ्गी महोदयेभ्यः पुनश्च धन्यवादाः। इमे व्यासत्री परिवारस्य अपि महान्तः सदस्याः। वयम् आगामि भानुवासरे पुनश्च पश्यामः तादृशाः ये संस्कृतस्य प्रचारकाः भवन्ति, ये संस्कृतस्य सुरक्षकाः भवन्ति, तेषां मुखारविन्दात् अस्माभिः त्रयः अनुरुद्धाः सन्ति। इदानीं यावत् कार्यक्रमः न स्थिरीकृतः। अस्तु, समय सञ्जातः। सर्वेभ्यः एकतन्त्रेण धन्यवादं व्याहरामः। शान्तिमन्त्रम् उपस्थापयितुं पण्डामहोदयाः प्रायशः न दृश्यन्ते। पण्डामहोदयाः सन्ति वा? न सन्ति। तर्हि अस्माकं गतिकृष्णमहोदयाः सन्ति। आं महोदय। शान्तिमन्त्रम् उपस्थापयन्तु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ देव शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वेदेवाः शान्ति ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। ॐ शान्तिः शान्तिः शान्तिः। धन्यवाद। अस्तु, इदानीम् अनम्यूट् कुर्वन्तु। विश्वकल्याणार्थं वयं प्रार्थनां करिष्यामः। अस्माकं संयोजकाः प्रशान्तकुमार महला महोदयाः सूचना सम्यक् प्रदत्ता। अहमपि वास्तवतः विस्मृतोऽस्मि यत् अद्य दिव्याङ्गजनानां कृते सर्वे भवन्तु सर्वे सर्वेभ्यो नमो नमः। जयतु भारतं भानं जयतु व्यासाय नमः। सर्वेभ्यो नमः। सर्वेभ्यो नमो नमः। महन्ति अस्ति शोभा।